जय माँ लक्ष्मी बंधुगण मोर ए श्रीजी भक्ति चैनल को आपण मानक स्वागत। आसतु आज आम श्रवण करवा गणेशंकर सिद्धि लक्ष्मी मंत्र। लक्ष्मी प्राप्ति एवं निजर आर्थिक समस्या गुड़िकर समाधान पाई एही स्तोत्र को 21 थर नित्य प्रति पाठ अथवा श्रवण करने आवश्यक। ओं नमो विघ्नराजाय सर्वसौख्य प्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविह विनाशनम् ओं ह्रां ह्रीं ह्रूं ह्रीं ह्रों ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं जपठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविह विनाशनम् ओं ह्रां ह्रीं ह्रूं ह्रीं ह्रों ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं जपठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविह विनाशनम् ओं ह्रां ह्रीं ह्रूं ह्रीं ह्रों ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं जपठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविह विनाशनम् ओं ह्रां ह्रीं ह्रूं ह्रीं ह्रों ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं जपठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविह विनाशनम् ओं ह्रां ह्रीं ह्रूं ह्रीं ह्रों ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं जपठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने
लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने
दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति
ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः
तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः।
इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदो शीतं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः
सिन्दूरारुणवस्त्रे च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रे च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रे च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देहः च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव
चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः
सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रे च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्तं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं च पठेत् भक्तिमान् नरः। तस्य देह च गेहं च स्वयं लक्ष्मीर्न मुञ्चति।